ये हि भगवान् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्षीनिव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयनया। रुद्राश्च एकादश प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षतु गर्भिणीम्। आदित्यद्वादश प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्या नित्यं रक्षत गर्भिणीम्। विनायकगणाध्यक्षा शिवपुत्रा महाबला प्रगृह्णीष्व बलिं च इमं सपत्यां।